ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषाणहम् अस्य पूर्वां रथमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्जां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्नुद मे गृहातु गन्धद्वारान्दुरादर्शा नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं मनसः कममाकूतिं वाचः सत्यमसीमहीं पशूनागुं रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्धमां श्रियं वाचज मे कुले मातरं पद्ममालिनीम् आपश्रुयन्तु स्निग्धानि चिक्लीतवसमे गृहे निज देवीं मातरं श्रियं वाचज मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहाम् आर्द्रां यक्करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयातु श्रीर्वच्चस्वमायुष्यमारोग्यमावेधात् पवमानं महीयते धान्यं धनं पशुं भूपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वङ्घ्यक्रामतो शासनानशने अभीं तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषां देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्म यद्मः शरद्दविः सप्तास्यासन् परिदयः त्रिस्सप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुम् अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्माद्यज्ञाः सर्वहुतः संभृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे चन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभयादतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावोरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य द्वैस्यः पद्यागुं शूद्रो अजायत
चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्नु यदास्ते धाता पुरस्ताद्यमुदाजहर चक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधिं तस्य त्वस्था विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा प्रतिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिन्व्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणाम् तच्चैयोरावृणीमहे गातुयज्ञायां गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्त्वद्विपदे चञ्चतुष्पते ॐ शान्तिः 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 ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मा स्वस्तिभिरति दुर्गाणि विश्वां पोश्च पृथिवी बहुला नवृर्वी भवातोकायतनयाय शय्योः विश्वानिनो दुर्गः जातवेदस्यन्दुर्ननावा दुरितातिपरिशीम् अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाचितगुं सहमानमुग्रमग्निगुं पुवेम परमास्तदस्तात् स नः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीढ्यो अध्वरेषु स्नाच्च होता नव्यस्य सस्यं स्वाञ्च आग्ने तनुवं पिप्रयस्व स्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्तिः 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 ॐ पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचिगुं शमयतु अन्तरिक्षगुं शान्तं तद्वाहिना शान्तं तन्मे शान्तगुं शुचिगुं शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचिगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तर्दिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिं नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिर्जाः शान्तिरश्वः शान्तिपुरुषः शान्तिर्ब्रह्मः शान्तिर्ब्राह्मणः शान्तिं शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगुं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः
येह श्रेश्च ह्रेश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामाग्रश्रेश्च ह्रेश्च धृतश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाः शिशुः आभिर्गेर्भिर्यदतो नवोडमाप्याय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अदते स्यामां ब्रह्म प्रावादिस्म तन्नो माहासीतु ॐ शान्तिः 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 ॐ सन्त्वा सिञ्चामि यजुषा प्रजामायुर्धनं च ॐ शान्तिः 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 ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठिता महावीरावीर्य ये वीर्मयेदि वेदस्य म आनेष्टश्रुतं मे मा प्रहासीरणेनादीतेनाहोरात्रान् सन्ददामृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवत्ववतु मावतु वक्तारमवतु वक्तारम् ॐ शान्तिः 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 ॐ आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमदो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोद निराकरणमस्त्वनिराकरणं मेस्तु तदा आत्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्तिः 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 ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः शान्तिः शान्तिः।